प्रारम्भं कुर्मः। अस्तु महोदय। जयति पराशरसूनुः सत्यवती हृदयनन्दनो व्यासः यस्यास्य कमलगलितं वाङ्मयममृतं जगत् पिबति। अत्र इदानीं यमेन सह संवादं कृत्वा तेन सह वादमपि कृत्वा एषा सावित्री पतिं जीवितवती, सत्यवन्तं जीवितवती इत्युक्ते अन्तिमवरं सा तदेव पृष्टवती, औरसपुत्रः अपेक्षितः इति। इत्युक्ते तत्र सत्यवतः एव साक्षात् पुत्रः प्राप्तव्यः, तर्हि सत्यवान् जीवितः भवेत् इति तात्पर्यतः सिद्धमेव। तदेव सा तत्र तमेव विषयं सा तत्र उपपादयति, प्रतिपादयति। तदा अन्ततो गत्वा यमेन अङ्गीकरणीयं भवति। इदानीं मार्कण्डेयः वदति, मार्कण्डेय उवाच तथेत्युक्त्वा तु तं पाशमुक्त्वा वैवस्वतो यमः धर्मराजः प्रहृष्टात्मा सावित्रीमिदमब्रवीत्। तथेत्युक्त्वा तु तं पाशं मुक्त्वा वैवस्वतो यमः। तं पाशमुक्त्वा, तं पाशात् मुक्त्वा अथवा तं पाशं मुक्त्वा इति तत्र पाशम् इत्यत्रापि प्रायः तत्र उपरि बिन्दुः अस्ति इति मन्ये। केवलं पाश इति एवं न भवति, पाशम् इति स्यात्। अस्तु, तथेत्युक्त्वा तु तं पाशं मुक्त्वा वैवस्वतो यमः। पाशं मुक्त्वा, पाशस्य विमोचनं कृतवान् इत्युक्ते पाशेन सत्यवन्तं बद्धवान् आसीत्, इदानीं पाशं मुक्तवान्, पाशं तत्र अपसारितवान्। वैवस्वतो यमः, यमः यमस्य विशेषणं वैवस्वतः इति। वैवस्वतः इत्युक्ते सूर्यस्य पुत्रः इति। विवस्वान् इत्युक्ते सूर्यः, विवस्वतः अपत्यं वैवस्वतः इति। एवञ्च वैवस्वतः यमः पाशं मुक्तवान्। धर्मराजः प्रहृष्टात्मा सावित्रीमिदमब्रवीत्। प्रहृष्टात्मा धर्मराजः, धर्मराजः इति यमः। यमस्य एवं बहूनि नामानि सन्ति, तत्र धर्मराजः इत्यपि नाम अन्यतमम्। एवञ्च प्रहृष्टात्मा, प्रहृष्टात्मा इत्युक्ते अत्र आत्मन् इति शब्दस्य तत्र वेदान्ते आत्मा इति यः उच्यते सः आत्मा न, अपि तु आत्मा इत्यस्य अत्र मनः इत्यर्थः। यस्य मनः प्रहृष्टं सः इति। आत्मन् इति शब्दस्य आत्मन् शब्दस्य बहवः अर्थाः उक्ताः सन्ति कोशे। शरीरम् इत्यस्ति, बुद्धिः इत्यस्ति, मनः इत्यस्ति, इन्द्रियाणि इत्यस्ति, तत्र एवं बहवः अर्थाः सन्ति। अत्र इदानीं मनः इत्यर्थः स्वीकरणीयम्। तत्र प्रसन्नचित्त इति तत्र व्याख्याने उक्तम्। चित्तम् इत्युक्ते मनस्सदृशमेव। तत्र अन्तःकरणचतुष्टये मनः अप्यस्ति, चित्तमप्यस्ति वेदान्तदृष्ट्या। एवञ्च सन्तुष्टः इत्यर्थः। प्रहृष्टात्मा इत्युक्ते सन्तुष्टः। सन्तुष्टः धर्मराजः यमः सावित्रीम् इदम् अब्रवीत्। इदं वाक्यं सावित्रीम् उक्तवान्। किमिति? एष भद्रे मया मुक्तो भर्ता ते कुलनन्दिनी तोषितोऽहं त्वया साध्वी वाक्यैर्धर्मार्थसंहितैः अरोगस्तव नेयश्च सिद्धार्थः स भविष्यति। तत्र अतिरिक्ता एका पङ्क्तिः अत्र अस्ति, अतः आवरणे दत्तवन्तः। अस्तु, एष भद्रे मया मुक्तो भर्ता ते कुलनन्दिनी। हे कुलनन्दिनी, हे भद्रे, एषः ते भर्ता मया मुक्तः। मया एषः पाशात् मुक्तः कृतः, पाशस्य विमोचनं कृतवान्, अतः इदानीं
पाशस्य बन्धनात् एषः मया मुक्तः। तोषितोऽहं त्वया साध्वी वाक्यैः धर्मार्थसंहितैः। किमर्थम् इति चेत् त्वया अहं सन्तोषितः, तव वाक्यैः अहं सन्तुष्टः हे साध्वी। कीदृशैः वाक्यैः? धर्मार्थसंहितैः, धर्मयुक्तैः अर्थयुक्तैश्च वाक्यैः। संहितमित्युक्ते सहितं युक्तम् इति। धर्मयुक्तैः अर्थयुक्तैश्च वाक्यैः अहं त्वया सन्तोषितः इत्युक्ते त्वं तादृशानि वाक्यानि उक्तवती इत्यतः अहं सन्तुष्टः। अरोगस्तव नेयश्च सिद्धार्थः स भविष्यति। सः इत्युक्ते तव भर्ता, अरोगः इत्युक्ते रोगरहितः, सिद्धार्थः च भविष्यति। सः नेयः, नेयः इत्युक्ते भवत्या सह नेतव्यः। चतुर्वर्षशतायुश्च त्वया सार्धमवाप्स्यति। इष्ट्वा यज्ञैश्च धर्मेण ख्यातिं लोके गमिष्यति। चतुर्वर्षशतायुश्च त्वया सार्धम् अवाप्स्यति। त्वया सार्धं चतुर्वर्षशतं वर्ष चतुर्वर्षशतम् इत्युक्ते 400 वर्षाणि इति, 400 इयर्स्। तावतां वर्षाणाम् आयुः प्राप्नोति एषः। त्वया सार्धम् इत्युक्ते त्वमपि 400 वर्षाणाम् आयुः प्राप्नोषि त्वमपि, एषोऽपि प्राप्नोति। इत्युक्ते भवन्तौ द्वावपि वर्षशतचतुष्टयम् इत्युक्ते 400 वर्षाणि यावत् जीविष्यतः। किं कुरुतः? इष्ट्वा यज्ञैश्च धर्मेण ख्यातिं लोके गमिष्यति। इत्युक्ते एषः तव भर्ता यज्ञैः इष्ट्वा, इष्ट्वा इत्युक्ते होमं कृत्वा, यागं कृत्वा इत्यर्थः। तत्र इष्ट्वा इति यत् क्रियापदमस्ति, इष्ट्वा इति क्त्वा प्रत्ययान्तं रूपं यदस्ति तत् इच्छति इत्यस्यापि क्त्वा प्रत्ययान्तं रूपं भवति। यजते इत्यस्यापि, यजते अथवा यजति इति उभयपदी सः, यजति इत्यस्यापि क्त्वा प्रत्ययान्तं रूपम् इष्ट्वा इत्येव। अत्र यजति इत्यस्य क्त्वा प्रत्ययान्तरूपम् उक्तमस्ति इष्ट्वा इति। यज्ञैः इष्ट्वा इत्युक्ते यज्ञकर्माणि कृत्वा इति तात्पर्यम्। तत्र यज्ञशब्दः अपि यजधातोः एव निष्पन्नः। इष्ट्वा इत्यपि यजधातोः क्त्वा प्रत्ययान्तं रूपम्। अयं तु तत्र शिष्टप्रयोगः एवमेव अस्ति। यज्ञैः इष्ट्वा सोमयागेन इष्ट्वा, सोमयागेन इष्टवान्, अश्वमेधेन इष्टवान्, राजसूयेन इष्टवान् इत्युक्ते तं यागं कृतवान् इत्यर्थः। एवं यज्ञैश्च इष्ट्वा अपि च धर्मेण, तन्नाम धर्मकार्याणि कृत्वा लोके ख्यातिं गमिष्यति। ख्यातिं गमिष्यति इत्युक्ते ख्यातिं प्राप्स्यति इति। अत्र गमिष्यति इत्यस्य प्राप्स्यति इत्यर्थः। लोके सः प्रसिद्धिं प्राप्नोति। त्वयि पुत्रशतं चैव सत्यवान् जनयिष्यति। सत्यवान् त्वयि पुत्रशतं जनयिष्यति। 100 पुत्राः जायन्ते भवतोः। ते चापि सर्वे राजानः क्षत्रियाः पुत्रपौत्रिणः। ते 100 पुत्राः ये जायन्ते ते सर्वेपि राजानः भविष्यन्ति, राजानः क्षत्रियाः भविष्यन्ति, पुत्रपौत्रिणः भविष्यन्ति। पुत्रिणः अपि भवन्ति, पौत्रिणः अपि भवन्ति। इत्युक्ते भवतां ये पुत्राः जायन्ते तेषामपि पुत्राः जायन्ते, पुनः तेषामपि पुत्राः जायन्ते। ख्यातास्त्वन्नामधेयाश्च भविष्यन्तीह शाश्वताः। पितुश्च ते पुत्रशतं भविता तव मातरि। न केवलं भवतः सत्यवतश्च पुत्राः जायन्ते, भवत्याः श्वशुरयोः, क्षम्यताम्,
तव मातरि, हा यत् सावित्रीम् उद्दिश्य वदन् अस्ति। इत्युक्ते अश्वपतेः सावित्र्याः पितुः मातुश्च 100 पुत्राः भविष्यन्ति इति। अत्र सर्वत्रापि 100 इति एका संख्या सहजतया प्रयुज्यते। तत्र एतत् कियता प्रमाणेन वास्तवम् इति न ज्ञायते। तत्र 100 इत्युक्ते साक्षात् शतसङ्ख्याकाः एव पुत्राः जायन्ते वा, अथवा अनेके पुत्राः इत्यस्मिन् अर्थे तत्र 100 इति प्रयोगः स्यात् तत्र सर्वत्रापि। तत्र गान्धार्याः अपि 100 पुत्राः जाताः इति, तन्नाम व्यासेन तत्र 100 करण्डकेषु अथवा पात्रेषु तत्र यः गर्भः पतितः गान्धार्याः, सः गर्भः 100 कृत्वा 100 करण्डकेषु पात्रेषु स्थापिताः इति। तत्रापि 100 इति शब्दः, 100 इति संख्या तत्रापि अनेके पुत्राः इत्यस्मिन् अर्थेऽपि स्यात् न, किन्तु तत्र महाभारते सर्वेषामपि नामान्यपि उक्तानि, अतः तत्र कथञ्चित् वयं 100 जनाः स्युः इति वक्तुं शक्नुमः। किन्तु अत्र सर्वत्रापि 100 इति यदा वदन्ति तदा तत्र अनेके पुत्राः इत्यर्थे एवं 100 इति प्रयोगः अत्र कृतः स्यात् सर्वत्र। पश्यामः इत्युक्ते एतस्य किमपि विवरणं कुत्रापि न प्राप्यते, अस्माभिः केवलम् ऊहा करणीया तावदेव। ख्यातास्त्वन्नामधेयाश्च तव नाम्ना एव ते प्रख्याताः भवन्ति। त्वन्नामधेयाः ख्याताः इत्युक्ते तव नाम्ना ते ख्याताः भवन्ति इति। इत्युक्ते सावित्र्याः पुत्राः इत्येवं ते सर्वे ख्याताः भविष्यन्ति। भविष्यन्तिः शाश्वताः। शाश्वताः इत्युक्ते सदाकालं, सर्वदा सदाकालं यावत् सर्वदापि ते ख्याताः भविष्यन्ति। पितुश्च ते पुत्रशतं भविता तव मातरि, तव मातापित्रोः 100 पुत्राः भविष्यन्ति। मालव्यां मालवा नाम शाश्वताः पुत्रपौत्रिणः भ्रातरस्ते भविष्यन्ति क्षत्रियास्त्रिदशोपमाः। मालव्यां मालवा नाम शाश्वताः पुत्रपौत्रिणः भ्रातरः। मालवी इत्युक्ते अत्र एतस्याः माता, तस्यां मालव्यां मालवाः नाम शाश्वताः पुत्रपौत्रिणः, ते अग्रे मालवाः इति प्रसिद्धाः भवन्ति। ते के? तव भ्रातरः, तव अनुजाः, ते सर्वे भविष्यन्ति। मालवाः इति ते प्रख्याताः भविष्यन्ति। तेऽपि पुत्रपौत्रिणः भवन्ति। पुत्रपौत्रिणः इत्युक्ते पुत्रवन्तः पौत्रवन्तः च इति। ते क्षत्रियाः त्रिदशोपमाः। त्रिदशाः इत्युक्ते देवाः, देवताः, देवतासदृशाः ते भविष्यन्ति। भ्रातरस्ते भविष्यन्ति क्षत्रियास्त्रिदशोपमाः। एवं तस्यै वरं दत्त्वा धर्मराजः प्रतापवान् निवर्तयित्वा सावित्रीं स्वमेव भवनं ययौ। एवं तस्यै वरं दत्त्वा धर्मराजः प्रतापवान् धर्मराजः इत्युक्ते यमः तस्यै एवं वरं दत्त्वा निवर्तयित्वा सावित्रीं निवर्तयित्वा प्रेषयित्वा स्वं भवनं ययौ। स्वं भवनम् इत्युक्ते यमलोकं, स्वभवनम् इत्युक्ते स्वस्य नगरीं सः ययौ यातवान्। याति इत्यस्य लिट्लकारः। याति यातः यान्ति इति यस्य क्रियापदस्य लट्लकाररूपाणि भवन्ति तस्यैव क्रियापदस्य लिट्लकारे प्रथमपुरुषे एकवचने ययौ इति, ययौ ययतुः ययुः इति रूपाणि। सावित्रीं निवर्तयित्वा, अत्र पश्यन्तु निवर्तयित्वा इति प्रयोगः कृतः। निवर्त्य इति वस्तुतः वक्तव्यम्। इत्युक्ते पाणिनीयक्रमः, पाणिनीयनियमानुसारं निवर्त्य इति भवेत्। अत्र नि इति उपसर्गः अस्ति इति कारणेन निवर्तते इति मूलं, वर्तते इति क्रियापदं नि इत्युपसर्गः
निवर्तते इति भवति, निजन्तप्रयोगः निवर्तयति इति। किन्तु तस्यापि निवर्त्य इत्येव यवन्तरूपं भवति। अत्र त्वाप्रत्ययान्तरूपमेव उक्तमस्ति। आर्षप्रयोगः स्वमेव भवनं ययौ। यमः सावित्रीं प्रेषयित्वा स्वं भवनं गतवान्। सावित्र्यपि यमे याते भर्तारं प्रतिलभ्य च जगाम तत्र यत्रास्या भर्तुः शावं कलेवरम्। इदानीं सत्यवतः शरीरं तत्रैव अस्ति, यत्र सः शयितवान् आसीत् तत्रैव तस्य शावं कलेवरम्। शावं कलेवरम् इत्युक्ते मृतदेहः इति। कलेवरम् इत्युक्ते देहः इत्यर्थः। अत्र कलेवरम् इति शब्दस्य प्रादेशिकभाषासु यदा कन्नडभाषायां कलेवरम् इति यदा प्रयुज्यते तदा मृतदेहः इत्यर्थे प्रयुज्यते, किन्तु वस्तुतः कलेवरम् इति शब्दस्य देहः अथवा शरीरम् इत्यर्थः तावदेव। शावं कलेवरम् इत्युक्ते मृतदेहः इति, किन्तु केवलं कलेवरम् इति शब्दस्य देहः इत्यर्थः तावदेव। तत्र कन्नडभाषायामपि यदा कलेवर इति शब्दस्य प्रयोगः क्रियते तदा तत्रापि मृतदेहः इत्यर्थे प्रयुज्यते। अन्यासु भाषासु न जानामि, तत्र कन्नडं मम भाषा इति कारणेन तत्र केवलं जानामि, अन्यत्र अहं न जानामि। भवतु। एवञ्च शावं कलेवरम् इत्युक्ते मृतदेहं, भर्तुः मृतदेहं यत्र आसीत्, यत्र जगाम तत्र यत्रास्या इत्यस्ति। तत्र आस्या इत्युक्ते असधातुः कदाचित् भवितुमर्हति, किन्तु असधातोः आस्या इति अथवा यत्र अस्य इति अपि अथवा यत्र अस्याः भर्तुः इति भवितुमर्हति। विसर्गलोपः जातः स्यात् तत्र। यत्र अस्याः भर्तुः, अस्याः इत्युक्ते सावित्र्याः इति स्वीकरणीयम्, इत्युक्ते विसर्गलोपः जातः इति स्वीकरणीयम्, तदेव रूपं स्यात्। यत्र अस्याः भर्तुः इत्युक्ते सावित्र्याः भर्तुः मृतदेहः यत्र आसीत् तत्र सा जगाम इति। सा भूमौ प्रेक्ष्य भर्तारमुपस्तुत्योपगृह्य च उत्सङ्गे शिर आरोप्य भूमा उपविवेशः। सा भूमौ प्रेक्ष्य भर्तारं भूमौ प्रेक्ष्य, भर्तारं तत्र भूमौ दृष्ट्वा, उपस्तुत्य इत्युक्ते क्षम्यताम्, उपसुत्य इति अस्ति, उपस्तुत्य इति न, उपसुत्य। उपसुनोति इति क्रियापदं स्वीकरणीयमत्र, यतोहि सुत्य इति उपसुत्य इत्येतत् उपसुनोति इत्यस्य भवितुमर्हति। किन्तु सुनोति इति शब्दस्य वस्तुतः स्क्वीज़् इत्यर्थः भवति। सुनोति, सवनं, अत्र उप इत्युपसर्गपूर्वकः सः धातुः प्रयुक्तः। अत्र विवरणे समीपं गत्वा इत्यर्थः दत्तः। अस्तु, उपसुत्य, उपगृह्य, उपगृह्य इत्युक्ते स्वीकृत्य, उत्सङ्गे शिर आरोप्य, तस्य सत्यवतः शिरः उत्सङ्गे आरोप्य स्व अङ्के स्थापयित्वा भूमौ उपविवेशः, भूमौ सा उपविष्टवती। तत्र वस्तुतः अत्र उक्ताः क्रियाः किञ्चिदिव इतस्ततः इति भाति। भूमौ उपविश्य तस्य शिरः उत्सङ्गे आरोपितवती इति वस्तुतः एवं क्रमः स्यात्। उत्सङ्गे शिर आरोप्य भूमौ उपविवेश इति, यतोहि उपविश्य खलु उत्सङ्गे शिरः स्थाप्यते।
शिरः स्थापयित्वा उपविष्टवती इति एतत् इत्युक्ते तत्र क्रियायाः सः क्रमः तत्र किञ्चित् इतस्ततः कृतः इति भाति। भवतु नाम आहत्य सा तत्र भूमौ उपविश्य तस्याः शिरः स्व अङ्के स्थापितवती इति विषयः। संज्ञाञ्च स पुनर्लब्ध्वा सावित्रीमभ्यभाषत प्रोष्य आगत इव प्रेम्णा पुनः पुनरुदीक्ष्य वै। संज्ञाञ्च सः पुनर्लब्ध्वा सावित्रीमभ्यभाषत। संज्ञां लब्ध्वा, संज्ञा इत्युक्ते तत्र प्रज्ञां प्राप्य सावित्रीम् अभ्यभाषत, सावित्र्या सह सम्भाषणं कर्तुम् आरब्धवान्। कथं? प्रोष्य आगत इव। प्रोष्य, प्रोष्य इत्युक्ते प्रवासं कृत्वा इति। प्रवासः इत्युक्ते कुत्रापि दूरदेशं गत्वा आगतः पतिः यथा पत्नीं तत्र प्रेम्णा, पत्न्या सह प्रेम्णा व्यवहरति इत्युक्ते बहुः कालानन्तरं मेलनम् इति कारणेन यथा सः पतिः पत्न्या सह प्रेम्णा व्यवहरति तद्वत् येषोऽपि कुत्रापि दूरदेशं गत्वा आगतवान् इव प्रेम्णा पुनः पुनः उदीक्ष्य, पुनः पुनः उदीक्ष्य इत्युक्ते उदीक्षते इत्युक्ते उपरि पश्यति इति। अत्र तु सः इदानीं शयितवान् अस्ति, अतः यतस्याः मुखं द्रष्टव्यं चेत् एवम् उपरि एव द्रष्टव्यम्, अतः उदीक्ष्य इति तस्मिन् अर्थे। पुनः पुनः उदीक्ष्य इत्युक्ते पुनः पुनः तां दृष्ट्वा सः सम्भाषणं कर्तुम् आरब्धवान्। सत्यवान् उवाच सुचिरं बत सुप्तोऽस्मि किमर्थं नावबोधितः क्व चासौ पुरुषः श्यामो योऽसौ मां सञ्चकर्षः। सुचिरं बत सुप्तोऽस्मि किमर्थं नावबोधितः। अहं सुचिरम् इत्युक्ते दीर्घकालम् इति। अतीव दीर्घकालं यावत् अहं सुप्तः अस्मि इति भाति। किमर्थम् अहं न अवबोधितः, किमर्थम् अहं न जागरितः इत्युक्ते भवती मां किमर्थं न जागरितवती। क्व चासौ पुरुषः श्यामः योऽसौ मां सञ्चकर्षः। यः पुरुषः श्यामः इत्युक्ते कृष्णवर्णीयः यः पुरुषः मां सञ्चकर्ष इत्युक्ते माम् आकृष्य नीतवान्, सः कुत्र? क्व इत्युक्ते कुत्र? सञ्चकर्ष इति कर्षति इति क्रियापदं, मूलं क्रियापदं सम् इति उपसर्गः, सञ्चकर्ष इति अत्र तस्य लिट्लकाररूपम्। क्व चासौ पुरुषः श्यामो योऽसौ मां सञ्चकर्षः। यः माम् आकृष्य नीतवान् सः पुरुषः कुत्र इति पृच्छति। सुचिरं त्वं प्रसुप्तोऽसि ममाङ्के पुरुषर्षभ गतस्य भगवान् देवः प्रजा संयमनो यमः। सुचिरं त्वं प्रसुप्तोऽसि ममाङ्के पुरुषर्षभ। सावित्री अपि वदति दीर्घकालं यावत् भवान् मम अङ्के सुप्तवान् आसीत्। गतस्य भगवान् देवः प्रजा संयमनो यमः। यः आगतः आसीत् सः यमः प्रजा संयमनः। प्रजा संयमनः इत्युक्ते प्रजानां नियन्त्रणं यः करोति सः इत्युक्ते प्रजानां कृते नियमान् कृत्वा यः तेषां नियन्त्रणं प्रजानां नियन्त्रणं यः करोति तादृशः देवः यमः सः आगतः आसीत्, सः गतवान् इदानीं, सः इदानीं गतः। विश्रान्तोऽसि महाभाग विनिद्रश्च नृपात्मज यदि शक्यं समुत्तिष्ठ विगाढां पश्य शर्वरीम्। विश्रान्तोऽसि महाभाग, विश्रान्तः असि। विश्रान्तः इत्युक्ते सम्यक् भवान् इदानीं विश्रान्तिं स्वीकृतवान् अस्ति। विनिद्रश्च, विनिद्रः इत्युक्ते निद्रां भवतः निद्रा समाप्ता अस्ति। हे नृपात्मज यदि शक्यं समुत्तिष्ठ विगाढां पश्य शर्वरीम्।
पश्य विगाढां शर्वरीं पश्य। विगाढा इत्युक्ते अतीव गहना इत्युक्ते डार्क् नैट् इति। तत्र रात्रिः सञ्जाता, सर्वत्रापि अतीव अन्धकारः सर्वत्र व्याप्तः। तादृशी शर्वरी, शर्वरी इत्युक्ते रात्रिः इति। तादृशी रात्रिः सञ्जाता अस्ति, अन्धकारः सर्वत्र व्याप्तः अस्ति। सः वनप्रदेशः इति कारणेन अन्धकारः इतोपि गाढः एव स्यात्। अतः यदि शक्यं समुत्तिष्ठ, उत्थातुं शक्नोति चेत् उत्तिष्ठतु इति वदति। अद्यापि मम किञ्चित् कासः, तत्र गत 2-3 दिनेभ्यः किञ्चित् कासः अधिकः सञ्जातः। किञ्चित् अनुवर्तनं कष्टम् इति भाति। अत्र समापयामो वा? भवन्तः प्रश्नान् प्रष्टुं शक्नुवन्ति। अस्तु महोदय। प्रतिमा भगिनी। प्रतिमा भगिनी, प्रतिमा पृच्छतु। म्यूट्। ಕನ್ನಡದಲ್ಲಿ ಮಾತನಾಡಬಹುದೇ? ಖಂಡಿತ ಖಂಡಿತ. ಅಂದ್ರೆ ನಾನು ಗೃಹಿಣಿ, ಸಂಸ್ಕೃತ ಕೇಳಬೇಕು ಅಂತ ಹೇಳ್ಕೊಂಡು ಕೇಳ್ತಾ ಇದ್ದೀನಿ, ಶ್ರವಣ ಸಂಸ್ಕೃತಿ ಬರ್ಲಿ ಅಂತ ಹೇಳ್ಕೊಂಡು. ಆದ್ರೆ ಅದೇ ನನ್ ಕಲೇವರ ಹೇಳಿದ್ನ, ಕಲೇವರ ಕನ್ನಡದಲ್ಲಿ ಕಲೇವರ ಅಂದ್ರೆ ಸತ್ತ ದೇಹ ಅಂತಲೇ ಎಣಿಸ್ಕೊಂಡಿದ್ದೆ ನಾನು. ಆದ್ರೆ ಈ ಕಲೇವರ ಅಂದ್ರೆ ಸತ್ತ ದೇಹ ಅಲ್ಲ, ದೇಹ ಅಂತ ಹೇಳಿದ್ರಲ್ಲ, ಅದು ಕೆಲವು ಗೊತ್ತಾಯ್ತು, ಖುಷಿ ಆಯ್ತು. ಹೌದೌದು, ಕನ್ನಡದಲ್ಲೂ ಕಲೇವರ ಅಂತ ಮೃತದೇಹಕ್ಕೆ ಹೇಳೋದು ಸಾಮಾನ್ಯ. ಆದ್ರೆ ಕಲೇವರ ಅಂತಂದ್ರೆ ಸಾಮಾನ್ಯ ದೇಹ ಅಂತ ಅರ್ಥ. In Telugu also Kalevaram means yeah. तत्र प्रादेशिकभाषासु सर्वत्रापि कलेवरम् इत्यस्य तत्र मृतदेहः इत्यर्थेव प्रयोगः क्रियते। तत्र अमरकोशे कायः, देहः, तनूः, गात्रं, कलेवरम् इति एते सर्वेपि शब्दाः शरीरस्य पर्यायवाचकाः। तं श्लोकं न स्मरामि सम्यक्, किन्तु तस्मिन् श्लोके कलेवरम् इत्यपि शब्दः अस्ति। कलेवर देह कलेवर। नमस्कार, धन्यवाद। Anyone else? महोदय, विजया भगिनी वदतु। शर्वरी इत्युक्ते रात्रिः खलु? शर्वरी इत्युक्ते रात्रि। अस्य संवत्सरस्य नाम शार्वरी इति अस्ति, अत्र कोऽपि सम्बन्धः अस्ति वा? यथा तत्र कोऽपि सम्बन्धः न स्यात्, यतोहि कस्यचित् एकस्य संवत्सरस्य रात्र्या सह सम्बन्धः इति तथा न स्यात्, वक्तुं न शक्यते। तत्र कदाचित् शर्वरी इति शब्दः अपि अन्यस्मात् कस्माचित् शब्दात् उत्पन्नः स्यात्, तस्मादेव शब्दात् शार्वरी इत्यपि शब्दः निष्पन्नः स्यात्। यथा शर्वर इति किमपि तत् द्रष्टव्यम्। अहं तस्य मूलं पदं किम् इति न जानामि। तत्र शर्वरी, शार्वरी इति एतेषां सर्वेषामपि मूलभूतं किमपि पदं स्यात्, कोऽपि शब्दः स्यात्, तत् किम् इति द्रष्टव्यम्। किन्तु संवत्सरस्य रात्र्या सह कोऽपि सम्बन्धः अस्ति इति कारणेन शार्वरी इति नामागतम् इति प्रायः न स्यात् तथा।
अस्मिन् संवत्सरे बहवः क्लेशाः अभवन् खलु, अतः प्रायः तर्हि इतोपि 60 वर्षेभ्यः पूर्वं यदा शार्वरी आसीत् तदानीं किं जातम् इति किं जातम् इति अहं तु वक्तुं न शक्नोमि, यतोहि अहं तु तदा न जातः एव। न केवलम् अहं, मम माता अपि न जाता तदानीम्। अतः अतः ये जाताः, ये स्मरन्ति तैः वक्तव्यं। किन्तु स्यादपि, अहं तद्विषये न जानामि। एतद्विषये दैवज्ञाः इत्युक्ते एस्ट्रालजर्स्, ज्योतिषिकाः ये सन्ति ते सम्यक् वदेयुः। अन्ये केऽपि किमपि प्रष्टुमिच्छन्ति वा? Ramachandran. Kannan. Kannan. Kannan, Malayalam Kannan also it's the Mahoday. same thing. Kalebaram has the same meaning as Deham, Shariram, Gatram, and all that. In one. In which language? In Malayalam. In Malayalam, it's a derivative. In Malayalam, same, okay. Yeah, it's derivative as Sanskrit only. But in limited sense, it can be used as a Bhuta, Shariram, Bhutatma, like that. It's also used. Very, very rare things. Normally, it refers to only Deham, Kayam, Tanu, Gatram, all that. No, even in Sanskrit, it is used very rarely. We don't see this word. No, it is not commonly used word. Even in Sanskrit, not only in our languages. Even in Sanskrit, it is very rarely used. But in Sanskrit, it is used in the sense Shariram, just Shariram, not dead body, mere body. Okay. In another couple of words meaning, one the word is Suchiram. So Chiram is also is for a long period of time. Chiram ityapi tatra Chiranjeevi. सत्यं दीर्घकालः इति। सुचिरम् इत्युक्ते सु इत्युक्ते इतोपि reinforces that chiram. किमिति? Suchiram means it's same meaning only, right? Yes, same meaning. Like that, the other word is Utsanga. Utsange. What is Utsanga is lap. Yes. I thought it was linked with Sangha. Uru. No, actually, Utsangha iti tatra Sangha iti shabdena kopi sambandhah nasti. Okay. Then one more thing is this Tridasha. Tridasha is Devata. Tridasha, Devata, Satyam. It's also a count. Tridasha is 3 times Dasha. Is it like that? No. Here Dasha is sthitihi or condition. Okay. Tatra Dasha iti tatra Hindi bhashayamapi Dasha iti vadanti. Dese iti Kannada bhashayam तत्र अन्य भाषासु एवं एतादृश शब्दाः स्युः। संस्कृते दशा इति शब्दः, तत्र देवतानां तिस्रः एव दशाः भवन्ति। बाल्यं, कौमारं, यौवनम् इति। वार्धक्यम् इति तेषां देवतानां नास्ति। मनुष्याणां चतस्रः दशाः भवन्ति। बाल्यं, कौमारं, यौवनं, ततः परं वार्धकम् इति।
किन्तु देवतानां वार्तकं नास्ति, केवलं तिस्रः एव दशाः, अतः देवताः त्रिदशाः इति वदन्ति, त्रिदशाः इति उच्यन्ते देवाः। महोदय, अन्यः प्रश्नः अत्र स्वम् इति पदस्य अन्यानि रूपाणि कानि, यथा स्त्रीलिङ्गे पुल्लिङ्गे वा? स्वः स्वा तथा वा? अत्र कुत्र आगतं? तत्र स्वशब्दस्य वस्तुतः अर्थद्वयमस्ति। स्वम् इत्युक्ते वन् सेल्फ् इति तस्मिन् अर्थे, तस्मिन् अर्थे यदि प्रयोगः क्रियते तर्हि स्वम् इति एतत् सर्वेषु लिङ्गेषु इत्युक्ते तत्र लिङ्गभेदः नास्ति। आत्मा इति यथा तथा आत्मानम् इतिवत् स्वम् इति। किन्तु स्वम् इति शब्दस्य स्वसम्बद्धाः इत्यर्थः अस्ति। तस्मिन् अर्थे यथा भवती उक्तवती तथा त्रिषु लिङ्गेषु रूपाणि भवन्ति। तत्र पुंलिङ्गे स्वः, स्वौ, स्वे इति रूपाणि, यतोहि तस्य सर्वनामत्वम् अस्ति। सर्वनामशब्दः इति कारणेन यथा सर्वः, सर्वौ, सर्वे तद्वदेव स्वः, स्वौ, स्वे, स्वं, स्वौ, स्वान्, स्वेन स्वाभ्यां स्वैः, स्वस्मै स्वाभ्यां स्वेभ्यः, स्वस्मात् स्वाभ्यां स्वेभ्यः, स्वस्य स्वयोः स्वेषां, स्वस्मिन् स्वयोः स्वेषु इत्येवं। तथैव स्त्रीलिङ्गेऽपि स्वा, स्वे, स्वाहा, स्वा, स्वे, स्वाहा, स्वया स्वाभ्यां स्वाभिः, स्वस्यै स्वाभ्यां स्वाभ्यः, स्वस्याः स्वाभ्यां स्वाभ्यः, स्वस्याः स्वयोः स्वासां, स्वस्यां स्वयोः स्वासु। नपुंसकलिङ्गे पुल्लिङ्गवत्। आरम्भे स्वं, स्वे, स्वानि इति प्रथमायां द्वितीयायां च, अनन्तरं पुल्लिङ्गवत्। किन्तु एतत् कस्मिन् अर्थे इत्युक्ते स्वसम्बद्धाः इति। इत्युक्ते सः स्वान् जनान् आहूतवान् इत्युक्ते स्वीयान् जनान् आहूतवान् इत्यर्थः। अथवा स्वं जनान् आहूतवान् इति अपि वक्तुं शक्यते खलु? स्वम् अत्र अव्ययम्। न, किन्तु अत्र स्वम् इति शब्दः अव्ययरूपेण न, अपि तु स्वम् इति आत्मा इत्यस्मिन् अर्थे नपुंसकलिङ्गशब्दः। ओ अस्तु अस्तु, अवगतम्। अकारान्त नपुंसकलिङ्गशब्दः इत्युक्ते सः आत्मानं बुद्धिमन्तं मन्यते इत्येवं एवं प्रयोगः अस्ति खलु। तत्र आत्मानम् इति स्थाने स्वम् इत्यपि प्रयोक्तुं शक्यते। सः स्वं बुद्धिमन्तं मन्यते। अस्तु महोदय, धन्यवादः। अस्तु महोदय, क्षम्यताम्, अद्य तत्र मम 2-3 दिनेभ्यः कासः किञ्चित् अधिकः जातः इति कारणेन चिन्ता मास्तु। अतीव तत्र बाधः भवति। इत्युक्ते तत्र निरर्गलतया वक्तुमेव न शक्यते। मध्ये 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 मया तत्र किञ्चित् कालं स्थित्वा वक्तव्यम् इति एवं क्लेशः भवति। अतः अग्रिमकक्षायां पूर्णं पठामः इति सर्वासु कक्षासु अहम् एवमेव आशां करोमि। चिन्ता मास्तु। अस्तु।
अग्रिमकक्षायां पठामः तर्हि शान्तिमन्त्रं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः महोदय। धन्यवादः महोदय, धन्यवादः। धन्यवादः महोदय। स्वागतं स्वागतं। शुभरात्रिः सर्वेभ्यः। शुभरात्रिः। शुभरात्रिः।